अथ चतुर्थोऽध्यायः उद्धव उवाच अथ ते तदनुज्ञाता भुक्त्वा पीत्वा च वारुणीम् तया बिभ्रंशितज्ञाना दुरुक्तैर्मर्म पस्पृशुः तेषां मैरेयदोषेण विषमीकृतचेतसाम् निम्लोचतिरवावासीद्वेणूनामिव मर्दनम् भगवान् स्वात्ममायाय गतिं तामवलोक्य सः सरस्वतीमुपस्पृश्य वृक्षमूलमुपाविशत् अहं चोक्तो भगवता प्रपन्नार्तिहरेणः बदरीत्वं प्रयाहीति स्वकुलं सञ्जिहीर्षुणा अथापि तदभिप्रेत जानन्नहमरिन्दम पृष्ठतोऽन्वगमं भर्तुः पादविश्लेषणाक्षमः अद्राक्षमेकमासीन विचिन्वन् दयितं पतिं श्रीनिकेतं सरस्वत्यां कृतकेतमकेतनम् श्यामावदातं विरजं प्रशान्तारुणलोचनम् दोर्भिश्चतुर्भिर्विदितं पीतकौशाम्बरेण च वाम ऊरावधिश्रित्य दक्षिणाङ्घ्रिसरोरुहम् अपाश्रितार्भकाश्वत्थ मकृशं त्यक्तपिप्पलम् तस्मिन् महाभागवतो द्वैपायन सुहृत्सख लोकाननुचरन् सिद्ध आससादयदृच्छया तस्यानुरक्तस्य मुनेर्मुकुन्दः प्रमोदभावानतकन्धरस्य आशृण्वतो मामनुरागहास समीक्षया विश्रमयन्नुवाच श्रीभगवानुवाच वेदाहमन्तर्मनसीप्सितं ते ददामि यत्तत् दुरवापमन्यैः सत्रे पुरा विश्वसृजां वसूनां मत्सिद्धिकामेन वसोऽत्ययेष्टः स एष साधो चरमो भवान मासादितस्ते मदनुग्रहो यत् यन्मां नृलोकान् रह उत्सृजन्तम् दिष्ट्या ददृश्वान् विशदानुवृत्त्या पुरा मया प्रोक्तमजायनाभ्ये पद्मे निषण्णाय ममादिसर्गे ज्ञानं परं मन्महिमा बभासं यत्सूरयो भागवतं वदन्ति इत्याद्रितोक्तः परमस्य पुंसा प्रतिक्षणानुग्रहभाजनोऽहं स्नेहोत्थरो मा स्खलिताक्षरस्तं मुञ्चः शुचः प्राञ्जलिरावभाषे कोऽन्विषते पादसरोजभाजां सुदुर्लभोऽर्थेषु चतुर्ष्वपीह तथापि नाहं प्रवृणोमि भूमन् भवत्पदाम्भोजनिषेवणोत्सुकः कर्माण्यनीहस्य भवो भवस्य ते
दुर्गाश्रयोथारिभयात् पलायनम् कालात्मनो यत् प्रमदायुताश्रयः स्वात्मन् रतेः खिद्यति धीर्विदामिह मन्त्रेषु माम्ब उपहूय यत्त्वा मकुण्ठिताखण्डसदात्मबोधः पृच्छेः प्रभो मुग्ध इवाप्रमत्त स्तन्नो मनो मोहयतीव देव ज्ञानं परं स्वात्मरः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम् अपि क्षमं नो ग्रहणाय भर्तुर् बदाञ्जसा यद् वृजिनं तरेम इत्यावेदितहार्दाय मह्यं स भगवान् परः आदिदेशारविन्दाक्ष आत्मनः परमां स्थितिम् स एव माराधितपादतीर्था दधीततत्त्वात्मविबोधमार्गः प्रणम्य पादौ परिवृत्य देव मिहागतोऽहं विरहातुरात्मा सोऽहं तद्दर्शनाह्लाद वियोगार्तियुतः प्रभो गमिष्ये दयितं तस्य बदर्याश्रममण्डलम् यत्र नारायणो देवो नरश्च भगवान् ऋषिः मृदु तीव्रं तपो दीर्घं ते पाते लोकभावनौ श्रीशुक उवाच इत्युद्धवादुपाकर्ण्य सुहृदां दुःसहं बधं ज्ञानेनाशमयत्क्षत्ता शोकमुत्पतितं बुधः सतं महाभागवतं व्रजन्तं कौरवर्षभः विश्रम्भादभ्यधत्तेदं मुख्यं कृष्णपरिग्रहे विदुरौ वाच ज्ञानं परं स्वात्मरः प्रकाशं यदाह योगेश्वर ईश्वरस्ते वक्तुं भवान्नोऽर्हति यद्धि विष्णोर्भृत्याः स्वभृत्यार्थकृतश्चरन्ति उद्धव उवाच ननु ते तत्त्वसंराध्य ऋषिः कौशारवोऽन्तिमे साक्षात् भगवतादिष्टो मर्त्यलोकं जिहासत श्रीशुक उवाच इति सह विदुरेण विश्वमूर्तेर् गुणकथया सुधया प्लावितोरुतापः क्षणमिव पुलिने यमस्वसुस्ताम् समुषित औपगविर्निशाम् ततोगात् राजोवाच निधनमुपगतेषु वृष्णिभोजे श्वधिरथयूथपयूथपेषु मुख्यः स तु कथमवशिष्ट उद्धवो यद्धरिरपि तत्यज आकृतिं त्र्यधीशः श्रीशुक उवाच ब्रह्मशापापदेशेन कालेनामोघवाञ्छितः संहृत्य स्वकुलं नूनं च
त्यक्षं देहमचिन्तयत् अस्माल्लोकादुपरते मयि ज्ञानं मदाश्रयम् अर्हत्युद्धव एवाद्ध सम्प्रत्यात्मवताम्बरः नोद्धवोऽण्वपि मन्यूनो यद्गुणैर्नार्दितः प्रभुः अतो मद्वयुनं लोकं ग्राहयन्निह तिष्ठतु एवं त्रिलोकगुरुणा सन्दिष्टः शब्दयोनिना बदर्याश्रममासाद्य हरिमीजे समाधिना विदुरोऽप्युद्धवाच्छ्रुत्वा कृष्णस्य परमात्मनः क्रीडयोपात्तदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं पशूनां विक्लवात्मनाम् आत्मानं च कुरु श्रेष्ठ कृष्णेन मनसेक्षितं ध्यायन् गते भागवते रुरोद प्रेमव्यूहलः कालिन्द्याः कतिभिः सिद्धा अहोभिर्भरतर्षभः प्रापद्यतः स्वः सरितं यत्र मित्रासुतो मुनिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे चतुर्थोऽध्यायः।